भवतां भवतीनां च हार्दं हार्दं स्वागतम् अभिनन्दनं च। मम ध्वनिः सम्यक्तया आयाति वा? ओम आं महोदय आयाति। भवतां क्या आगच्छति महोदय? महोदय। तो अंशु महोदय प्रारम्भं कुर्मः वा? अंशु महोदय प्रारम्भं कुर्मः वा? ओम आम् अस्माकं मुख्यातिथि महोदयाः समागताः सन्ति। अहं चिन्तयामि अधिकं विलम्बं न कुर्मः, आरम्भं कुर्मः इति। अस्तु। अखण्डं सच्चिदानन्दम् अवाङ्गमनस्सगोचरम् आत्मानमखिलं धारयम् आश्रयेभीष्टसिद्धये गजाननं भूतगणादिसेवितं कपित्थजम्बुफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। धन्यवादः। वस्तुतः यथा वयं सर्वेपि जानीमः यत् अस्माकं कक्षासु प्रत्येकस्मिन् मासे बौद्धिकसत्रस्य आयोजनं भवति। अतिथयः आगच्छन्ति एवञ्च संस्कृताय अस्माकं मार्गदर्शनं कुर्वन्ति। तथैव अद्यापि उत्तरप्रदेश संस्कृत संस्थान पक्षतः अस्माकं कक्षायां बौद्धिकसत्रं समाचर्यते। वस्तुतः वयं सर्वेपि प्रशिक्षकाः प्रयत्नशीलाः भवामः यत् प्रत्येकस्मिन् मासे कश्चित् विशिष्ट अतिथयः आगच्छन् चेत् एवं येषां वचनं श्रुत्वा वयं सर्वेपि प्रेरिताः भवामः। अस्मिन् मासे ये अतिथयः महोदयाः सन्ति तेषां कृते तो वयं केवलं कल्पनाम् एव कर्तुं शक्नुमः यत् अस्माकं भारते एतादृशाः विद्वांसाः अपि सन्ति ये निस्वार्थरूपेण सर्वदा संस्कृतसेवायां संलग्नाः भवन्ति। अंशु महोदय केवलम् एकवारम् एव प्रार्थनां कृतवन्तः कि महोदय वार्तां कृतवन्तः महोदय अस्मिन् मासे अस्माकं कक्षायां बौद्धिकसत्रम् अस्ति। यदि भवतः समीपे समयः अस्ति भवान् समयं दातुं शक्नोति तर्हि महोदय भवान् से आगच्छन्तु। महोदय अनुक्षणेमेव उक्तवन्तः यत् संस्कृताय अहं सर्वदा रिक्तः एव भवामि, अहम् अवश्यमेव आगमिष्यामि। महोदयाः एतादृशेषु व्यस्तेषु समयेषु स्वकीयं समयं दत्तवन्तः। महोदयाय हार्दिकम् अभिनन्दनं च अस्ति, स्वागतं च अस्ति। यथा अस्माकं भारतीय परंपरा अस्ति, भारतीय संस्कृति अस्ति, वयं सर्वेपि संस्कृतं पठामः, संस्कृत संस्कृति अस्ति। यदि कस्यचित् कार्यक्रमस्य प्रारम्भः भवति तो ईशवन्दनाया एव भवति। कारणं तस्य अस्माकं कार्यक्रमः निर्विघ्नतया भवेत्, एतदर्थं वयं तत्र ईशवन्दनया एव कार्यक्रमस्य प्रारम्भं कुर्मः। अतः वयं चरामः, अधिकं समयं न स्वीकृत्य वयं रुद्राष्टकाय शक्ति दुबे महोदयाय प्रार्थयामि आगत्य रुद्राष्टकं करोतु। शक्ति दुबे महोदय। अस्ति वा? संभवतः शक्ति दुबे महोदय उपस्थिता नास्ति, अतः साक्षात् राजन दुबे महोदयं प्रार्थयामि आगत्य
मङ्गलाचरणं करोतु। अस्तु, धन्यवादः। मम ध्वनिः सम्यक्तया श्रूयते वा? आम्। अस्तु, आम्, भवतः ध्वनिः आयाति, सम्यक्तया आयाति। अस्तु गणेश महोदय, आम्, आरम्भं कुर्मः। वन्दे वाणी विनायकौ सानन्दमानन्दवने वसन्तम् आनन्दकन्दम् सानन्दमानन्दवने वसन्तम् सानन्दमानन्दवने वसन्तम् आनन्दकन्दम् हतपापवृन्दम् वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये। धन्यवादः। श्रीविश्वनाथाय शरणं प्रपद्ये। बहुशः धन्यवादाः। वीणां वादयन्ती सरस्वती नमः। ततः सरस्वती वन्दनायै अहं कोमल गोपाल महोदयां प्रार्थयामि आगत्य लौकिकमङ्गलाचरणं करोतु। कोमल गोपाल महोदय। आं महोदय। राजगोपाल महोदय, माइक। सरस्वती वन्दनम्। यावतीन्दुसारे प्रभुना या रुद्रवास्त्रावृता या या श्रीकृष्णरत्नार्पणा या ब्रह्मांसितशङ्कर प्रभृति देवविश्वरूपा मां पातु सरस्वती भगवती शेषजाड्यापा सुराब्रह्मविचार परमा आद्यां जगाद्यापिनी वीणा पुस्तके वाणीम् अभयदाम् जाड्यान्धकारा हस्ते स्फाटिकमालिकां विदधति पद्मासने संस्थिता वन्दे तां परमेश्वरीं भगवती बुद्धिप्रदां शारदाम्। धन्यवादः। आम्, धन्यवादाः। मधुरेण कण्ठेन सरस्वती वन्दनां कृतवती भगिन्यै कोटिशः धन्यवादाः। वस्तुतः
येन माध्यमेन वयम् अत्र पठामः तत्र संस्थानस्य एका गीतिका अस्ति। अतः संस्थानगीतिकां कर्तुम् अहं रमेशचन्द्र महोदयं प्रार्थयामि आगत्य संस्थानगीतिकां प्रस्तौतु। श्रीमतः रमेशचन्द्र महोदय। आम्, नमो नमः सर्वेभ्यो। इदानीं संस्थानगीतिका। श्रुतिसारभारविचारहारं ग्राहयत् प्रतिपलमलं निजसंस्कृतिं जनमोहिनीं संवर्धयत् कविकुलकलम्। ऋषिमुनिमहापुरुषादिभूषित संस्कृतं जनयत् श्रुतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम्। वसुधादिकविकमनीय रचना सारकं गुडिमन्दिरं भवभूति पञ्चमवेद भारत भाव भावन चन्दिरं कवि कालिदास कलाकलापं दर्शयत् कवि संस्थितं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतं। प्राकृत कवित्व विकासकं मृदुपालिकाव्यविभावकं पुरुषार्थपथ संसर्जकं प्रादेशिकं गुरुदर्शकं भाषा प्रसारण धर्मलीनं लौकिकं बुधभावितं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम्। योगप्रयोगपुरोहितादि सुराष्ट्रवैभवरक्षकं निद्रानिमीलितचक्षुषां द्रुतमेव नेत्रविमोचकं साहित्यदर्शनमूलभित्ति नवीन कविगुणशोधकं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतं उत्तरप्रदेशजमद्भुतं। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्। जयतु भारतं, जयतु संस्कृतं। धन्यवादाः महोदयाय। वस्तुतः अस्माकम् अतिथयः समागताः सन्ति। एकवारं वयं वाक्पुष्पैः महोदयानां स्वागतं कुर्मः। अतः स्वागतगीताय अहं स्वाति धारगुणे महोदयम् आह्वयामि। आगत्य स्वागतगीतं प्रस्तौतु। स्वाति धारगुणे महोदय। सर्वेभ्यो नमो नमः। महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः। गुरुगिर्वाणभाषाया त्वदीयं स्वागतं कुर्मः। दिनन्नो धन्यतममेतत् इयं मङ्गलमयी वेला। वयं यत् बालका एते त्वदीयं स्वागतं कुर्मः। न काचित् भावना भक्तिः न काचित् साधना शक्तिः परं श्रद्धा कुसुमाञ्जलिभिः
त्वदीयं स्वागतं कुर्मः महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः किमधिकं ब्रूमहे श्रीमन् कं न बाला विस्मृतिनेया त्वदीयं स्वागतं कुर्मः महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः। सुंदरम शोभनम। अस्तु, वस्तुतः सूर्यपरिचयस्य आवश्यकता नास्ति। सूर्यस्य परिचयं सूर्यस्य पुरतः दीपप्रज्वलनं भवति, तथापि एकवारं वयं परिचयं कुर्मः। अतः परिचयार्थम् अस्माकं प्रशिक्षकः श्रीमान् अंशु महोदयः अत्र उपस्थितः अस्ति। अतः अंशु महोदयं प्रार्थयामि आगत्य महोदयस्य परिचयं कारयतु। अंशु महोदय। नमस्ते, नमो नमः। मम ध्वनिः आगच्छति वा? आगच्छति महोदय। अत्र आम्। महत् सौभाग्यस्य विषयः अस्माकं आदरणीयाः परम विद्वांसः डॉक्टर ब्रह्मदेव रामतिवारी महोदयः समागताः। एते महोदयः भारतीय प्रशासनिक सेवायां सन्ति, IAS अधिकारिणः सन्ति। एते महोदयः असम मेघालय कैडर इत्यस्मिन् तत्र 6+2 वर्ष इति बैच मध्ये महोदयस्य तत्र चयनं जातमासीत्। वर्तमाने महोदयः मेघालये मुख्य निर्वाचन अधिकारी इति पदेन कार्यं कुर्वन्तः सन्ति। तथा च तत्र माननीयः राज्यपालः मेघालय सर्वकारः तस्य आयुक्तः सचिवः च महोदयः। महोदयस्य विषये यदि वदामि चेत् संस्कृतं यत्र यत्र महोदयः तत्र तत्र। एवमेव महोदयस्य तत्र परिचयः वर्तते। मूलतः महोदयः उत्तरप्रदेशस्थाः एव सन्ति। बस्ती जनपदस्य महोदयः सन्ति। तत्र महोदयः पूर्वम् अत्र कर्णपुरे, यत्र उत्तरप्रदेशः कर्णपुर जनपदमस्ति, तत्र महोदयः जिलाधिकारी रूपेण अपि स्वकीयां सेवां महोदयः प्रदत्तवान्। तत्र कानपुर विकास प्राधिकरण इत्यस्य तत्र VC अपि आसन् महोदयः। तत्र बहुषु पदेषु महोदयस्य उत्तरप्रदेशे कार्यं जातम्। तत्र मेघालय सर्वकारे अपि बहुषु पदेषु महोदयेन तत्र स्वकीय दायित्वस्य निर्वहनं कृतं। वर्तमाने तथैव महोदयस्य सर्वं कार्यं चलति। संस्कृतस्य कार्यं सर्वत्र भवेत्, एतया निष्ठया एव महोदयः सर्वत्र संस्कृत माध्यमेनैव स्वकीयं कार्यं सम्पादयति। यथा भवन्तः जानन्ति, भारतीय प्रशासनिक सेवासु कदाचित् अस्माकं तत्र गणवेशः अस्माकं यः तत्र भवन्ति चेत् फॉर्मल इति भवन्ति, परन्तु महोदयस्य तथा स्वभावः वर्तते। महोदयः यत्र यत्र गच्छति अस्माकं तद् व्यवहारिक पोशाक यत् सन्ति, व्यवहारिक गणवेशः यदस्ति तद् धौतवस्त्रं कारांशुकमिति धारयित्वा स्वकीयं कार्यं सम्पादयति। महोदयस्य विषये यदि गूगल मध्ये सर्च कुर्मः चेत् बहु किमपि ज्ञातुं शक्नुमः। तावत् अहम् एतावदेव परिचयं महोदयः। धन्यवादः। सत्यमेव उक्तं भवन्तः यत् महत् सौभाग्यस्य विषयोऽयं यत् महोदयः अस्माकं सम्मुखे समुपस्थिताः सन्ति। तस्मिन् क्रमे वयम् अग्रे चलामः। अत्र अस्माकं अहोरात्रं सर्वदा संस्कृतसेवायां सर्वदा संलग्नाः भवन्ति। तादृशाः अस्माकं धीरज महोदयः अत्र समुपस्थिताः सन्ति। अस्माकं समन्वयक महोदयः अत्र समुपस्थिताः सन्ति। महोदयः सर्वदा अस्मान् प्रेरयन्ति। अतः साक्षात् महोदयं
विनिवेदयामि आगत्य संस्थानस्येति वित्तं स्वागतभाषणं च कुर्वन्तु सादरं निवेदयामि। श्रीमन्तः धीरज मठाणी महोदय। यावच्चिरन्तनमजं पुरुषं जरन्तं संचिन्तयामि निखिले जगति स्फुरन्तं तावद्बलात् स्फुरति हन्त हृदन्तरे मे गोपस्य कोऽपि शिशुरञ्जनपुञ्जमञ्जू रत्नाकरधौतपदा हिमालयकिरीटिनीं ब्रह्मराजर्षिरत्नाढ्यां वन्दे भारतमातरं वन्देऽहं भारतीं मातरं गङ्गयामुनसंश्रयां हिमगिरिशिरः कान्तिं सिन्धुसन्ततिपावनीं उत्तर प्रदेश संस्कृत संस्थानेन भारतीय स्वातन्त्र्ये संस्कृतस्य संस्कृत विदुषां च योगदानम् इत्येतं विषयमालक्ष्य समायोजितेऽस्मिन् प्रेरणासत्रे माता सौभाग्येन अद्य सम्प्राप्ताः अस्माकं मुख्यमन्त्रीमहोदयाः। अद्य अस्माकम् अत्यन्तं सौभाग्यं वर्तते यत् भवन्तः मुख्यवक्तृत्वेन अत्र विराजन्ते। महनीयानां तत्र कर्मठ प्रशासनिकानाम् आध्यात्मपरायणानां संस्कृत साहित्ये गाढपरिचितानां श्रीमतां डॉक्टर ब्रह्मदेव तिवारी वर्याणाम् अहं पुष्पैः हृद्यं स्वागतम् अभिनन्दनं च वच्मि। पूर्वी उत्तर प्रदेशस्य बस्ती जनपद वास्तव्यानां सरयूतीरे सेविनां ग्राम्य जीवनात् आरम्भं शिक्षाम् अवाप्य इलाहाबाद विश्वविद्यालये कृते परास्नातकानां लब्धस्वर्णपदकानां श्रीमताम् अभिनन्दनं विधाय अद्य वयं सर्वेपि धन्याः। परिचये यथा उक्तं श्रीमन्तः अधुना मेघालय राज्ये उपजिल्लाधिकारी जिल्लाधिकारी वा रूपेण कार्यं निर्वहन्ति। अद्य अस्माकं सौभाग्यं भविष्यति यद् एतद् यत् शीर्षकमस्ति तद् आधाय भवतां वयं मार्गदर्शनं प्राप्स्यामः। एतस्मिन्नेव क्रमे अस्माकम् अस्य कार्यक्रमस्य प्रेरणा श्रोतॄणां मान्य निदेशकवर्याणां श्रीमतां श्री विनय श्रीवास्तव महोदयानां प्रशासनिकानां श्रीमतां दिनेश कुमार मिश्र वर्याणाम् अस्याः योजनायाः योजना प्रभारिणां श्री भगवान सिंह चौहान वर्याणां वयं सर्वेपि स्वागतं कुर्मः। सत्रस्यास्य समायोजकानां समेषामपि प्रशिक्षक बान्धवानां तत्र अस्य सत्रस्य सञ्चालकानां श्री गणेश द्विवेदी महोदयानाम् अथ च अंशु गुप्ता ललन बाबू मौर्य गणेश दुबे विनय श्रीवास्तव इत्येषाम् अभिधानानां सर्वेषामपि सत्रस्यास्य कृते कृतभूरिपरिश्रमाणां भवतामपि अत्र हृदयम् अभिनन्दनं व्याहरामि। अथ च अस्मिन् कार्यक्रमे ये भागं ग्रहीष्यन्ति मङ्गलाचरणम् आरभ्य शान्तिमन्त्रं यावत् येषां शिक्षार्थिनाम् अत्र सहभागिता वर्तते तेषां समेषामपि एकतन्त्रेण स्वागतं व्याहृत्य सत्रस्यास्य सञ्चालने प्रत्यक्षतया परोक्षतया च येषाम् अत्र सहयोगः अस्माभिः अवाप्तः तेषां सर्वेषामपि वाक्पुष्पैः अभिनन्दनं व्याहृत्य अद्यतन यः विषयः अस्ति यद् भारतीय स्वातन्त्र्ये संस्कृतस्य संस्कृतविदुषां च योगदानम् अस्मिन् पृथ्वीतले बिरला एव कश्चित् मनुष्यः स्यात् यो निज राष्ट्रं निज जन्मभूमिं च प्रेम्णा न पश्येत। रामायणे भगवतः श्रीरामेण उक्तम् अभिस्वर्णमयी लङ्का न मे लक्ष्मण रोचते जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। अन्य भाषायाः ये भाषिणः सन्ति तद्वदेव संस्कृत कवीनामपि लेखने राष्ट्रस्य नवयूनः जागरूकान् कर्तुं
कार्यमकरोत्। एते कवयः दृश्य श्रव्य काव्य रूपेण जनमानसे राष्ट्रीय भावनां सम्पादितवन्तः समुत्पादितवन्तश्च। पराधीनतायाः रज्जुभिर्बद्धां भारतभूमिं स्वतन्त्रां कर्तुम् एतेषां संस्कृतकवीनां रचनाभिः जनानाम् अन्तःकरणं सरदेव प्रकम्पितम् आसीत्। एतस्य राष्ट्रस्य स्वतन्त्रतायै सर्वेषामपि संस्कृतभाषा भाषिणां संस्कृतकवीनां संस्कृतविदुषां च लेखानां महत् तत्र योगदानम् अवर्तत। तत्र तेष्वेव अर्वाचीनकवयः यथा श्रीमन्त रामनाथ तर्क रत्न महोदयः बांग्लादेशीय, सः स्वीये काव्ये लिखति हिनस्ति शौर्यं रुचिरं रुणग्धि भिनक्ति भित्तिं विवृणोति चित्तं पिनष्टि नीतिं च युनक्ति दास्यं हा पारतन्त्रं निरयं विनक्ति। सर्वेपि पारतन्त्रम् अत्यन्तं गर्ह्यम् इति प्रतिपादितवन्तः। सुसभ्यपाये स्वपिनो जहीमा स्वातंत्र मंत्रा मतंत्रितोद्य उभागमायां परतंत्र्यायां यशोधनानां शरणं हि मृत्यु। अर्थात यदि मित्रु समक्षं समागतः तर्हि स्वातंत्र्यं मृत्यु समक्षे समागते सत्यपि न परित्यक्तव्यम्। पंडित क्षमाराव महोदय पुणे वास्तव्य ब्रूते यद् तथापि देशभक्तां जातोस्मि विवशीकृतः अतः एतोस्मि तद्गन्तुं मुद्यता मन्तधीरपि। वयं भवेम अल्पबुद्धया निर्बलिनः तथापि अस्माभिः देशभक्तिः सदैव देशभक्त्या वशीभूतेन भवितव्यम्। अग्रे तावत् गंगा प्रसाद उपाध्याय महोदय 81-अष्टादशशततमे वर्षे तत्र स्वकीये काव्ये ब्रूते यत् पश्येत को वा स्वहित विषयान् स्वार्थ भावान् विहाय रक्षेत को वा रिपुगणकरात् देश धन्यं धनं वा कुर्यात् को वा परवसहतां मातरं शल्यसूना शून्यां को वा भव्यां भरतधरणीं मोचयेत् शत्रुपाशात्। अर्थात कस्तावत् तादृश वर्तते यः स्वार्थस्य परित्यागं विधाय देशधनस्य रक्षां कुर्यात्, कस्तावत् शत्रुभिर्बद्धां मातृभूमिं मोचयेत्। अग्रे तस्मिन्नेव क्रमे आकांक्षा मातृमलं नृणां न हृदये साध्यस्य पूर्तो क्वचित् योग्या एव ददाति वाञ्छितफलं विश्वम्भरा सर्वदा। यावत् दुष्ट गुणास्त्यजेन्न जनतां जातीय घातकान् तावत् शक्तिमुपेति नेव नचवा मुच्येत् पराधीनताम्। अर्थात दास्यात् कथं वयं मुक्ता भवेम इत्येतमेव विषयं समादृत्य सर्वेपि अर्वाचीन कवयः अपि प्राचीनास्तु सन्त्येव। तो सर्वदैव पारतन्त्रम् अत्यन्तं गर्ह्यम् अत्यन्तं निन्दितम् अस्माकं संस्कृत कविभिः तत्र प्रतिपादितं। यया भारतीय जनता तत्र जागरूका अभवत्। एतस्मिन्नेव क्रमे प्रयाग वास्तव्येन श्रीमता हजारी प्रसाद द्विवेदी शास्त्रिणा उक्तं त्रिधाराणां यस्मिन् पृथग्वां संगमावर स्वस्वरूप भिन्नानां दिशति लहरीणां कलकलैः गुणैर्जाते रूपरिह जगति भिन्नेरपि जनैः मिथ्या संगन्तव्यं सुमति सुख सिद्ध्यैः सहृदैः। अर्थात अस्माभिः सर्वैरपि सहृदैः यथा गांग यामुन सरस्वतीनां धाराणां यः संगमः विद्यते तया समुत्पन्ना या कलकल ध्वनिः अस्ति तद्वदेव अस्माकं जाति अस्माकं धर्म अस्माकं रूपाणि यानि सन्ति सर्वाण्यपि सम्मिल्य वयं राष्ट्रहिताय सम्मिल्य कार्यं कुर्मः। तो एतदेव तत्र द्वित्राणि एतानि पद्यानि तत्र समुल्लिख्य कथम् अस्माकं संस्कृत कविभिः पराधीनतायाः निन्दनं विहितं, तेन कथं भारतीय जनमानसं जागरूकं सत् भारतीय स्वतन्त्रताय तत्र स्वकीयं महत् योगदानम् अमर हुतात्मनां यद् योगदानं विद्यते तद् अस्माभिः अद्यतने दिने सर्वदैव संस्मरणीय वर्तते। इत्येतावत् विषयं समुपस्थाय अहं तावत् मुख्य अतिथि महोदयानां तत्र एकेन पद्येन स्वागतं विधाय स्वीयं वाचम् अत्रे विरमामि। प्रशासन क्षेत्र विचक्षणो यः संस्कृत साहित्य परागरश्च
जनहिते नित्यमनन्यचेताः तं ब्रह्मदेवं शिरसा नमामि, तं ब्रह्मदेवं शिरसा नमामि। सादरं तावत् संचालक महोदय धन्यवादं विधाय भवतां सर्वेषां पुनरेकवारं स्वागतं च कृत्वा अहं तावत् विरमामि। जयतु संस्कृतं, जयतु भारतं। नमो नमः। सादरम्। निश्चयेन महोदयेन तं देवं शिरसा नमामि, तत्र ब्रह्मदेवं शिरसा नमामि। धन्यवादः महोदयः। महोदय उक्तवन्तः कि वयं निश्चयेन महोदयानां मार्गदर्शनं प्राप्स्यामः। तो महोदयानां कृते अल्पसमये सार्गर्भितवचोभिः महोदयः सर्वम् इतिवृत्तम् उक्तवन्तः एव। अतः साक्षात् वयं केवलम् एकं कार्यं कुर्मः। कारणं किमस्ति, समयः अधिकः अस्ति। तो महोदयानां कृते अपि समयं देवमस्ति, अतः केवलं वयम् एकमेव कार्यक्रमम् अत्र उपस्थितः अस्ति श्रीमान् नीलेश महोदयः। तो कथम् अस्माकं कक्षा चलति, कथं शिक्षकाः पाठयन्ति, अथवा कक्षायां किं किं भवति, एतत् सर्वं वक्तुम् अहं श्रीमान् नीलेश महोदयं सादरं प्रार्थयामि आगत्य अनुभवकथनं करोतु। निमेषद्वयमेव महोदय, भौतिकं समयं भवान् अपि न स्वीकरिष्यति, अतः निवेदनमस्ति नीलेश महोदय आगत्य स्वस्य अनुभवं वदतु। श्रीमान नीलेश महोदय, मम ध्वनिः आयाति वा? आम्, सम्भवतः अत्र नीलेश महोदयः उपस्थितः नास्ति। नीलेश महोदयः नास्ति, तत्र विनायकस्य नन्दननाटकम् इति कारयतु तावत्। आम्, तो सम्भवतः अत्र नीलेश महोदयः उपस्थितः नास्ति, अतः साक्षात् अहं विनायकम् आह्वयामि। एकः बालकः अस्ति, सः सर्वदा संस्कृताय संलग्नः भवति, संस्कृते सर्वदा सः प्रयत्नशीलः अपि भवति। अतः विनायकम् आह्वयामि, आगत्य नन्दनन्दाष्टकम् इति प्रस्तौतु। सुचारुवक्त्रमण्डलं शुक्लरत्नकुण्डलं सुचर्चिताङ्गचन्दनं नमामि नन्दनन्दनं सुदीर्घनेत्रपङ्कजं शिखिखण्डमूर्धजम् अनन्दकोटिमोहनं नमामि नन्दनन्दनं सुनासिकाग्रमौक्तिकं स्वच्छन्ददन्तपङ्क्तिकं नवाम्बुदाङ्गचिक्कळं नमामि नन्दनन्दनं करेण वेणुरञ्जितं गतिकरेन्द्रगञ्जितं दुकूलपीतशोभनं नमामि नन्दनन्दनं त्रिभङ्गदेहसुन्दरं नखाद्युतिसुधाकरम् अमूल्यरत्नभूषणं नमामि नन्दनन्दनं सुगन्धाङ्गसौरभम् उरोविराजिकौस्तुभं स्फुरत्श्रीवत्सलाञ्छनं नमामि नन्दनन्दनं वृन्दावन सुनागरं विलासनुगवाससं स्फुरत्श्रीवत्सलाञ्छनं नमामि नन्दनं व्रजाङ्गनासुनायकं सदा सुखप्रदायकं जगन्मनः प्रलोभनं नमामि नन्दनन्दनम्। धन्यवादः। जयतु संस्कृतं, जयतु भारतं, नमामि नन्दनन्दनं। मधुरेण कण्ठेन
नन्दनन्दाष्टकं कृतवन्तः स्वागतं कुर्मः। धन्यवादाः। वस्तुतः इदानीं वयं बहु अधिकं समयं न स्वीक्रियते। साक्षात् अतिथिमहोदयं प्रार्थयामि आगत्य आशीर्वदन वचनान् अस्माकं मार्गदर्शनं कुर्वन्तु। श्रीमन्तः अतिथिमहोदयः, स्वागतम् अस्ति महोदय। बहुत धन्यवादाश्च सर्वेषां कृते प्रणमामि, नमस्कारम्, अभिवादनं च। उत्तर प्रदेश संस्कृत संस्थानस्य वरेण्यनिदेशकः श्री विनय श्रीवास्तव महाभागाः, अन्ये वरेण्य अस्मिन् कार्यक्रमे समुपस्थिताः वरेण्य अतिथिगणाः, सर्वे प्रतिभागिनः, श्री धीरज ओझा महाभागाः येन अति सुंदरम वैदुष्यपूर्णम विषयं प्रस्तुतः येन विनायकं च बहु सुंदरम बालकोऽयम् अति सुंदरम संस्कृत भाषायाः माधुर्येण वयं तृप्तवन्तः। सम्प्रति अस्मिन् कार्यक्रमस्य योजना कृते उत्तर प्रदेश संस्कृत संस्थानं शुभेच्छां ज्ञापयामि। सर्वेषां प्रतिभागिनश्च कृते शुभेच्छां ज्ञापयामि। ये प्रतिभागिनः, ये सर्वे ये प्रशिक्षकाः सन्ति संस्कृत भाषायाः प्रचार प्रसार कार्यक्रमे येऽपि सन्नद्धाः, ते सर्वे अभिनन्दनीयाश्च इति मंगलाचरणं करोमि। वर्णानाम् अर्थसंघानां रसानां छन्दसामपि मंगलानां च कर्तारौ वन्दे वाणी विनायकौ। वागर्थावेव संपृक्तौ वागर्थः प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ इति वाणी विनायकयोः च भवानी शंकरयोश्च कृपा सर्वेषां कृते भवतु इति प्रार्थयामि। सम्प्रति विषयो अस्ति स्वातंत्र्य संग्रामे। वैदेशिक शासन समय 19 शताब्द्यां संस्कृत साहित्यस्य किं योगदानं वर्तते, ततः विषयोऽयम् अति समीचीनम्। परह्यः एव वयं सर्वे 79 स्वातंत्रता दिवसस्य कार्यक्रमे समुपस्थिताः। देशः अस्माकं वरेण्यः माननीय प्रधानमन्त्रिणस्य उद्घोषणा कृतवन्तः। अति वयं सर्वे अस्मिन् अमृतकाले सप्तचत्वारिंशदुत्तर-द्विसहस्रतमे वर्षे यावत् भारतं विकसित भारत कृते वयं सर्वे सन्नद्धाः, वयं सर्वे निमग्नाः। अस्मिन् अमृतकाले वयं किं करणीयम्, ये के संस्कृतानुरागिणाः सन्ति तेषां किं दायित्वम् इति विषयम् अपि विषयेन सह एव बहु समीचीनम् कि ये के वय अस्माकं पूर्वजाः ते भारतस्य स्वातंत्र्य प्राप्ति कृते बहवः प्रयत्नाः कृतवन्तः। भारतं तु स्वतंत्रतां प्राप्त, भारत देशे स्वतंत्रता याता स्वाधीन भारत 8 दशक यात्रायां अस्मिन् यात्रायां विकासस्य अनेकं च मीलपत्थरं प्राप्तवन्तः। अस्माकं देशे सम्प्रति तृतीया दीर्घतमा अर्थव्यवस्था रूपेण बहु समादृता। स्वातंत्र वैदेशिक नीति अस्माकं देशे प्रतिपालिता। भारतं तु
अयम निज परो वेति गणना लग चेतसाम उदार चरिता नाम तो वसुधैव कुटुंबकम इत्यस्मिन् भावनायाः भारत देशो प्रतिदर्शत्वेन वर्तते निरपेक्षत्वात् सैनिक गुटेभ्यो अस्मिन् संसार पटले यत् किंचित भौतिकतायाः आच्छादनम आसीत् अवर्तत यत् किंचित द्वेषपूर्ण वातावरणम दृश्यते हिंसाया वातावरणम दृश्यते आधुनिकतायाः नाम्ने एके आचरणम अस्माकं अर्थव्यवस्थाया कृते बाजारे एव दृश्यते तत्सर्वे बहु चिन्तनीया अपि सम्प्रति अस्माकं नवयुवतीनां कृते अनेके समस्या वर्तन्ते एतस्मिन् समस्याया कृते वयं सर्वे जे के अस्माकं राजनेतारः वर्तन्ते जे के अधिकारिणः वर्तन्ते समाजे ये बौद्धिक जनानां चिन्तकानां वर्तन्ते ते सर्वे चिन्ता करणीया योजना अपि करणीया कथम् अस्माकं विकसित भारते मूल्य प्रधान नीति प्रधान नैतिकता प्रधान भारतस्य निर्माणं वयं करणीयम् यदि इतिहासे स्वातंत्र्य संग्रामे नैतिक मूल्यानां कृते वयं तु नैतिक मूल्यानां पटले आंग्ल शासकैः एकेन अस्माकं विभाजनं करणीयं विभाजने यत् किंचित् प्रयत्नं कृतवन्तः ते सर्वे एतेषां दुष्परिणाम भारतस्य स्वातंत्र्य समये एव भारतस्य दुःखद विभाजनत्वेन अपि सञ्जातः अतः 14 अगस्त अस्मिन् दिनाङ्के विभाजन विभीषिका दिवसत्वेन अपि अस्माकं राष्ट्रः चिन्तयति एतत् कृते अस्माकं वयं सर्वे प्रधानमंत्री महोदयस्य अभिनन्दनं करोमि वयं तु स्वातंत्र काले यत् किंचित् दर्शयामः तत्र बाल गंगाधर तिलक महोदयस्य ये बहु संस्कृतानुरागिणः अवर्तत गीतायाः उपरि कर्मयोग गीता श्रीमद् भगवद गीता कर्मयोग प्रधान ग्रंथोऽयम् इति तेन गीतायाः भाष्ये प्रतिदर्शितवन्तः श्री विवेकानंद स्वामी विवेकानंद संपूर्ण संसार पटले संस्कृत भाषायाः संस्कृत मूलक अस्माकं संस्कृतेः किं किं योगदानं किं च करणीयं वयं सर्वेषां भारतीय जनानां गौरवान्वितो कृतवन्तः स्वामी दयानंद सरस्वती महाभागस्य योगदानं तु स भारतीय राष्ट्रवादस्य संस्थापकत्वेन अपि दर्शितवन्तः आर्य समाजस्य योगदानम् अपि बहु प्रशंसनीयं वर्तते कि यथा संस्कृत उत्प्रेरिताः संस्कृत भाषायां ईदृशाः महापुरुषैः बहु योगदानं कृतवन्तः यत् किंचित् विचारं राष्ट्रवादी विचारं तस्मिन् काले एवं महापुरुषैः मार्गं दर्शितवन्तः भारतीय स्वातंत्र्य संग्रामे संस्कृत भाषायामपि आधुनिक युगस्य प्रवर्तनं सञ्जातः पंडिता क्षमाराव महोदया जगन्नाथ पाठक महोदयाः अंबिका दत्त व्यास महोदयाः ये वेंकटेश्वर शास्त्री महोदयाः यदि भवान् शिवराज विजय महाकाव्यं पठति
तर्हि जानाति कीदृक् संस्कृत स्वातंत्र संग्रामे भारतीय जनानां मने गौरवान्वित करणीयं मनसि राष्ट्र प्रेमस्य आधानं कर्तुं ये सर्वे संस्कृत लेखकाः संस्कृत कवयः यत् किंचित प्रयासं शक्यः ते सर्वे कृतवन्तः। संस्कृत साहित्येपि वयं सर्वे संस्कृत भाषायाः प्राचीनतया अस्य संस्कृत परंपरायाः समृद्धि वयं सर्वे जानामि एव, किंतु आधुनिक काले संस्कृत भाषायाः योगदान विषये संस्कृत भाषायाः आधुनिक साहित्य विषये तादृक् परिमाण चिंतनं न भवति। वयं सर्वे यदा परास्नातक कक्षायां अध्ययनं कृतवान् तदा आधुनिक संस्कृत साहित्य विषये अति अल्प एव कोर्स इति अवर्तत, तथापि एके संस्कृतानुरागिणः एके संस्कृत लेखकाः संस्कृत कवयः अद्यापि संस्कृत भाषा अहम तो पंडित अभिराज राजेंद्र मिश्र महोदय से एकम संस्कृत कृते उद्बोधनं श्रुतवन्तः संस्कृत दिवस कार्यक्रमे 25 वर्ष पूर्वे सः नम्रता म्रियते न मरिष्यति वा। तो संस्कृत भाषा सर्वदा चिरजीविनी भारतीय स्वातंत्र संग्रामे भारतीय संविधाने भी यदि भवन्तः जानन्ति भारतीय संविधाने संस्कृत भाषायाः प्रचारस्य कृते संस्कृत भाषा सर्वेषां भारतीय भाषाणां बहवः भारतीय भाषाणां जननी तथा सर्वेषां भाषाणां कृते बहु घनिष्ठ संबंधम् अपि संस्कृत भाषायाः वर्तन्ते। तमिल भाषा संस्कृत भाषायाः सहोदरी इति रूपेण अस्माकं महर्षयः दर्शितवन्तः। ये किंचित् विभाजनकारिणः विभाजन चिंता निमग्ना भारत देशे तमिल भाषा प्राचीना संस्कृत भाषा प्राचीना पाली भाषा प्राचीना ईदृक् विचारं विषयं निधाय वयं आधुनिक विद्यार्थिनः मने विप्रतिपत्तिं जनयन्तः तेषां कृते अस्माकं निवेदनं कर्तव्यं तत्तु भक्ति आंदोलने संस्कृत भाषायाः पुनरुत्थान कृते यत्किंचित् प्रयत्नं शंकराचार्य महोदयेन कृतवन्तः सः तस्य जन्मस्थानं कुत्र आसीत्? केरल प्रान्ते एव आसीत्। वयं सर्वे इति कथां जानन्ति वा न जानन्ति वा तमिल भाषा तु यदा नृत्यावसाने नटराज राजौ ढक्कां वादितवन्तः तस्मिन् काले दक्षिण थापतः संस्कृत भाषायाः 14 सूत्राणि आयातः और वाम थापतः तमिल भाषायाः सूत्राणि अपि सः एव जनयन्तः इति एव एका मान्यता वर्तन्ते। महर्षि अगस्त्य उत्तर दक्षिण भारतस्य संयोजकत्वेन वयं सर्वे जानीमः। तथा तमिल भाषायाः विचारकः कवि राष्ट्रकविः सुब्रह्मण्यम भारती महोदयेन सुष्ठुक्तम् अस्मिन् विषये। महात्मा गांधी ये अस्माकं राष्ट्रपिता इत्येन मन्यन्ते, सः अपि संस्कृत भाषायाः कृते संस्कृत साहित्य कृते भगवद्गीता या प्रेरणां प्राप्य स्व अहिंसा पथम सत्यस्य पथम अहिंसा पथम दर्शितवन्तः।
यत् पथम न केवलम भारत देशस्य स्वातंत्र्य कृते अपितु सर्वेषां अफ्रीका महादेशस्य देशानां अमेरिका देशस्य यत् किंचित देशानां एशिया महादेशस्य बहवः देशानां कृते भी स्वातंत्र्य प्राप्ति मार्गो अभवत्। सः मार्गः मूलः कुत्र आसीत्? अस्य मार्गस्य मूलः संस्कृत साहित्ये संस्कृत परंपरायाम् एव दर्शनीयम्। प्रार्थना समाजे भारतस्य प्रथम स्वातंत्र्य संग्रामे तावत् पूर्वमपि यत् आंग्ल भाषायाः प्राच्य भाषायाः विषये विवादं ब्रिटिश काले ईस्ट इंडिया कंपनी अस्य शासन काले अस्माकं देशे आसीत्। 19 शताब्द्याः प्रारंभिक काले प्रारंभिक दशके तत्र लॉर्ड मैकाले महोदयः प्राच्य भाषायाः परंपरां न्यूनीकृत्य आंग्ल भाषा माध्यमेनैव शिक्षा भारते प्रचलति इति स्थापना कृतवन्तः। दुर्भावनातया संस्कृत भाषायाः संस्कृत शिक्षण परंपरायाः अपि अनेन निर्णयेन क्षीणता जाता। यदि वयं पश्यामः 14 उत्तर 88 तमे वर्षे शिक्षायाः उपरि एकः प्रतिवेदनम् आसीत्। अस्मिन् प्रतिवेदने इति उक्ता यत् भारत देशे 70% अधिक जनाः लेखने पाठने च सक्षमो वर्तन्ते। किंतु यदि वयं स्वातंत्र्य काले संख्यां दर्शयामि तस्मिन् काले अस्माकं देशे साक्षरतायाः सीमा किम् आसीत्? अति न्यूना संजाता। कस्मात् कारणात्? अस्मिन् काले तो 28% जनाः एव किंचित पठने पाठने लेखने वा किंचित सक्षमाः वर्तन्ते। कथं 70% न्यूनीकृत 27 इत्यस्मिन् प्रतिशते कथम् आयाता शिक्षायाः स्तरोऽयम्? कथं भारत देशः अविकसितो भूत्वा ब्रिटिश जनाः ईस्ट इंडिया कंपनी भारत देशस्य धनं समृद्धिः अस्य बहिर्गमनस्य सिद्धान्तं स्वातंत्र्य काले ये जनाः प्रतिपादितवन्तः ते सर्वेपि तस्य विषयेपि अस्माकं ये संस्कृत कवयः लेखकाश्च वर्तन्ते तस्मिन् काले ते तस्योपरि अपि निज लेखनी योजनां कृतवान्। पंडिता क्षमाराव महोदया यत् सत्याग्रह गीता लिखितवती, सत्याग्रह गीता महात्मा गान्धिनः किं योगदानं, कथं तु सत्याग्रहेन अहिंसा सत्य अनयोः मार्गेण स्वातन्त्र्यं प्राप्नुं वयं शक्नुमः अस्मिन् विषये प्रतिदर्शं सा दर्शितवती। ईदृक् स्वातंत्र्य पर संस्कृत साहित्ये बहवः काव्यकर्मणि वर्तते, लेखानि च वर्तन्ते। ते सर्वस्य एतेषां साहित्यस्य समीचीन अध्ययनं तु वयं करणीयम्। अस्मिन् विषये यत् गोष्ठी समायोजिता उत्तर प्रदेश संस्कृत संस्थानस्य अस्मिन् सत्रे, एतत् कृते अहं सर्वेषाम् आयोजकानां बहु अभिवादनं करोमि, शुभेच्छां च ज्ञापयामि। विषयोऽयं बहुचिन्तनीयम्। अस्मिन् विषयस्योपरि बहवः गोष्ठिनः समायोजितव्या। बहु समीचीनोऽयं विषयोऽयं। भूरि भूरि प्रशंसां करोमि।
साधुवादं च ज्ञापयामि। इत्यस्मिन् किञ्चिदपि मम निवेदनवत् सम्प्रति अहं निज वक्तव्यं समाप्तं करोमि। पुनश्च भवन्तः अस्मिन् अवसरं मां दत्तवान् एतत् कृते सर्वेषां कृते धन्यवादं च ज्ञापयामि। जयतु संस्कृतं, जयतु भारतम्। उत्तर प्रदेश संस्कृत संस्थान से कृतेपि बहुशः शुभाशयाश्च। बहुत धन्यवादाः। नमो नमः। धन्यवादः महोदय। नैकशः धन्यवादाः। वस्तुतः यथा अस्माकं विषयः आसीत् भारतीय स्वातन्त्र्ये संस्कृतस्य संस्कृतविदुषां च यत्किमपि योगदानम् अस्ति तस्मिन् विषये महोदयः सर्वमपि अल्पसमये एव सारगर्भितवचोभिः अस्माकं मार्गदर्शनं कृतवन्तः। अस्माकं मार्गदर्शनं कृतवन्तः वा वयं श्रुत्वा सर्वेपि प्रेरिताः, अविसिञ्चिताः, गद्गदाः। यथा पूर्वमेव अंशु महोदय, धीरज महोदय अपि उक्तवन्तः यत् महत् सौभाग्यस्य विषयोऽयं यद् अस्माकं सङ्घे एतादृशाः विद्वांसाः समुपस्थिताः सन्ति। तो एकमेव निवेदनमस्ति महोदय कि यदा कदापि भवतः समीपे समयः भवेत् तर्हि निश्चयेन एतादृशीं गोष्ठ्याम् आगत्य अस्माकं मार्गदर्शनं कुर्वन्तु, अस्मान् प्रेरयन्तु च। महोदयानां कृते कोटिशः धन्यवादाः। तत्तु मम सौभाग्यं भविष्यति। भवान् यदा कथयतु, अहं तु भवतः सह यत् किञ्चित् वार्तायाः किमपि अवसरं प्राप्नुमः तत्र प्राप्स्यामि, तत्र मम सौभाग्यं। पश्यन्तु महोदय, पश्यन्तु वयं पूर्वमेव उक्तवन्तः एकं महोदय कि वयं सर्वेपि जानीमः कि अहं पूर्वमेव उक्तवान् आसीत् कि अंशु महोदय केवल एकवारमेव उक्तवन्तः महोदय अस्माकं गोष्ठी अस्ति, भवतः आगमनं भविष्यति। तो महोदय तो तत्क्षणेव उक्तवन्तः कि अहं सर्वदा संस्कृताय तु संलग्नः एव भवामि, सर्वदा रिक्तः भवामि, भवान् केवलं वदतु, अहम् अवश्यमेव आगच्छामि इति किञ्चित् अंशु महोदयः अपि वक्तुम् इच्छति। आम् अंशु महोदय। महोदय एकम् इतोपि निवेदनम् अस्ति तत्र मम पक्षतः, अस्माकं संस्थान शिक्षकानां पक्षतः, समन्वयकगणानां पक्षतः। यथा उत्तरप्रदेश संस्कृत संस्थानं एतादृशी योजनां सञ्चालयति। अत्र वयं बहु परिश्रमं कुर्मः, जनान् निःशुल्कं पाठयामः, संस्कृत सम्भाषणं शिक्षयामः। पुनः एषा योजना इतोपि विस्तरिता भवेत्। तन्निमित्तं भवतां समेषां ये अस्माकं संस्कृतज्ञाः आधिकारिकपदेषु उपस्थिताः सन्ति, ये उच्चपदेषु तत्र उपस्थिताः सन्ति, यदि तेषां प्रतिस्पन्दनं वयं प्राप्नुमः लिखितरूपेण कदाचित्, तु अस्माकं एषा योजना इतोपि तत् विस्तारिता भवितुं शक्यते इति निवेदयामि। यदि महोदयः सम्भवति चेत् भवान् स्वपदपक्षतः, स्वकार्यालयपक्षतः एकवारम् अस्माकं कृते अवश्यमेव अवश्यमेव। निश्चयेन महोदय, धन्यवादाः। अस्तु, तो धन्यवादाः तो अभवतेव, किन्तु तथापि अस्माकं शिक्षिकाः अत्र उपस्थितः अस्ति, श्रीमन्तः विनय प्रकाश महोदयः। तो अहं विनय प्रकाश महोदयं निवेदयामि, प्रार्थयामि आगत्य अत्र ये उपस्थिताः सन्ति सर्वेपि तेषां कृते धन्यवाद ज्ञापनाय भवान् आगच्छन्तु, धन्यवादं ज्ञापयन्तु। श्रीमन्तः विनय प्रकाश महोदयः। सर्वेभ्यो नमः। उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां प्रथम द्वितीय स्तरीय संस्कृत भाषा शिक्षण कक्षाणां माध्यमेन भारतीय स्वातन्त्र्ये संस्कृतस्य विदुषां च योगदानम् इत्यस्य विषये प्रेरणा सत्रं समाचर्यते। तस्य अंतर्गते आयोजिते कार्यक्रमे अस्मिन् भवतां सर्वेषामपि हार्दं धन्यवादं विज्ञापयामि।
अद्य अस्माकं सौभाग्यं यत् संस्कृतस्य परम विद्वांसः अस्मन् मध्ये समागताः सन्ति। तावद् अहं समागतेभ्यः मेघालय प्रदेशस्य राज्यपालः, IAS आयुक्तः, सचिवश्च इत्येतान् पदान् समलङ्कुर्वतेभ्यः डॉक्टर ब्रह्मदेवराम तिवारी वर्येभ्यः विद्वान् मान्येभ्यः कार्यक्रमस्य अस्य मुख्यवक्तृभ्यः हार्दं धन्यवादं विज्ञापयामि। सत्रस्य प्रेरणादायकेभ्यः अस्मत् संरक्षकेभ्यः मान्य निदेशकेभ्यः विनय श्रीवास्तव महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। संस्थानेन संचालितायाः समग्र संभाषण योजनायाः योजना प्रभारी रूपेण यः दायित्वं निर्वहति तेभ्यः प्रधान सहायकेभ्यः श्री भगवान सिंह चौहान वर्येभ्यः हार्दं धन्यवादं विज्ञापयामि। समग्र प्रशिक्षणम् येषां नेतृत्वे सम्पाद्यते तादृश प्रशिक्षण प्रमुखेभ्यः सुधीश कुमार मिश्र महोदयेभ्यः हार्दं धन्यवादं विज्ञापयामि। योजना समन्वयने, कक्षा प्रबंधने, प्रशिक्षक प्रबंधने च निरन्तरं निरतेभ्यः प्रशिक्षण समन्वयकेभ्यः श्री धीरज मैथाड़ी, श्री दिव्य रंजनः, सुश्री राधा शर्मा इति एतेभ्यः हार्दं धन्यवादं विज्ञापयामि। सत्र संचालने सहकृतवद्भ्यः अंशु गुप्ता, लल्लन बाबू मौर्यः, राजन दुबे, गणेश दत्त द्विवेदिनश्च इति एतेभ्यः हार्दं धन्यवादं विज्ञापयामि। कार्यक्रमे मंगलाचरणं, गीतिका, प्रतिभा प्रदर्शनम् इति एतेषु भागग्रहणं ये कृतवन्तः तेभ्यः शिक्षार्थिभ्यः अन्येभ्यः उपस्थितेभ्यः योजनायाः अस्याः प्राणभूतेभ्यः शिक्षार्थिभ्यः अन्य सामाजिकेभ्यः च हार्दं धन्यवादं विज्ञापयामि। पुनः पूर्णेन पुनरेकवारं धन्यवादम्। भवतः सादरं धन्यवादं विज्ञापयामि। वस्तुतः वयं सर्वे जानीमः यत् उत्तर प्रदेश संस्कृत संस्थान परिषदः एषा कक्षा निःशुल्करूपेण सर्वदा प्रचलति। प्रत्येकस्मिन् मासे 5 दिनाङ्कतः 27 दिनाङ्कपर्यन्तं एतादृशी कक्षा प्रथमस्तरीया एवं च द्वितीयस्तरीया कक्षाः प्रचलन्ति। तत्र समयानुसारं भवन्तः कक्षायाः चयनमपि कर्तुं शक्नुवन्ति। संस्थानस्य लिङ्क् अस्ति, भवन्तः प्रसारयन्तु। अत्र निःशुल्करूपेण अस्ति, अतः संशयताय बहु अधिकं न करणीयमस्ति। सर्वत्र लिङ्क् प्रसारयन्तु, जनान् आह्वयन्तु, आगच्छन्तु। अत्र प्रातः कालात् आरभ्य रात्रौ 9 वादनपर्यन्तं कक्षाः प्रचलन्ति। भवन्तः आगत्य अत्र संस्कृतस्य अध्ययनं कुर्वन्तु, संस्कृतं वदन्तु, जयतु संस्कृतं, जयतु। तो कार्यक्रमः समाप्तिं प्रति गच्छति। इदानीम् अहं साक्षात् अस्माकं शिक्षकः अत्र उपस्थितः अस्ति, श्रीमान् राजन दुबे महोदयः। अतः सूचनायै अहं राजन दुबे महोदयम् आकारयामि, आगत्य सूचनां ददातु यत्किमपि अस्ति। अस्तु, धन्यवादः। नमः संस्कृताय सर्वेभ्यः। सूचना एषा अस्ति यत् श्वः आरभ्य वयं यस्मिन् समूहे वयं स्मः तत्र स्वस्य समूहे एव यः लिङ्क् भवति तेनेव लिङ्क् माध्यमेन वयं कक्षां करिष्यामः। श्वः आरभ्य एतद् लिङ्क् अद्यतन कृते एव केवलम् आसीत्। श्वः आरभ्य यथा पूर्वं भवन्तः पठन्तः आसन् तथैव पठिष्यन्ति। पुनः अपरं सूचना तु भवन्तः प्राप्तवन्तः एव अस्माकं गणेश महोदयेन यथा उक्तं प्रत्येकस्मिन् मासे कक्षाः चलन्ति। तत्र वयं स्वस्य कृते तु कुर्मः एव, अन्येषां सामाजिकजनानां छात्राणां कृते
यत्र कुत्रापि वयं गच्छामः तत्र सर्वत्र संस्थानस्य कार्यक्रमस्य विषये चर्चां कुर्मः। नाम तत्र पुनः वदामः, वेब्सैट् अपि अस्ति, पुनः समूहे भवतां सर्वेषां प्रशिक्षकः सर्वदा लिङ्क् इत्यादिकं शेर् करोति एव पञ्जीकरणाय। तद् वयं स्व अङ्गुलीमाध्यमेन स्व वाट्सप् समूहे एव वयम् अपि मिलित्वा अन्यत्र सर्वत्र तत्र शेर् कुर्मः। एतदपि वयं कर्तुं शक्नुमः। एषा एव सूचना अस्तु। धन्यवादः। नमः संस्कृताय। धन्यवादाः। के साथ धन्यवादाः राजेन्द्र महोदयाय। इदानीं वयं शान्तिमन्त्राय अस्माकमेव छात्रा अस्ति प्रीति शर्मा महोदया। प्रीति शर्मा महोदयम् आकारयामि, आगत्य शान्तिमन्त्रं च करोतु। धन्यवाद गुरुजी। प्रीति शर्मा महोदया, स्वागतम्। धन्यवाद गुरुजी। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। सर्वेभ्यः नमो नमः। नमो नमः। धन्यवादाः। नमो नमः सर्वेभ्यो। सर्वेपि जनस्मरन्ति एकं कार्यं करोतु। नगरे नगरे ग्रामे ग्रामे विंशति संस्कृतवाणी